नमो भगवते वासुदेवाय। श्रीशुक उवाच दुर्योधनसुतां राजन् लक्ष्मणां समितिञ्जयः स्वयंवरस्थामहरत्साम्बोजाम्बवती सुतः कौरवाः कुपितावोचुर्दुर्विनीतोऽयमर्भकः कदर्थीकृत्य नः कन्यामकामामहरद्बलात् बध्नीते मन्दुर्विनीतं किं करिष्यन्ति वृष्णयः येऽस्मत्प्रसादोपचितान् दत्तान्नो भुञ्जते महीम् निगृहीतं सुतं श्रुत्वा यद्येष्यन्तेह वृष्णयः भग्नदर्पाः शमञ्जान्ति प्राणा इव सुसंयताः इति कर्णस्य लोभोरिर्यज्ञकेतुः सुयोधनः साम्बमारेभिरे बद्धुं कुरु वृद्धानुमोदिताः दृष्ट्वानुधावतः साम्बोधार्तराष्ट्रान् महारथः प्रगृह्य रुचिरञ्चापन्तस्थो सिंह इवैकलः तन्ते जिघृक्षवः क्रुद्धास्तिष्ठतिष्ठेति भाषिणः आसाद्य धन्विनो बाणैः कर्णाग्रण्यः समाकिरन् सोपविद्धः कुरु श्रेष्ठ कुरुभिर्यदुनन्दनः नामृष्यत्तदचिन्त्यार्भः सिंहः क्षुद्रमृगैरिव विस्फोर्ज्य रुचिरञ्चापं सर्वान् विव्याधसायकैः कर्णादीन् षड्रथान् वीरांस्तावद्भिर्युगपत्पृथक् चतुर्भिश्चतुरो वाहानेकैकेन च सारथीन् रथिनश्च महेश्वासांस्तस्य तत्तेभ्यपूजयन् तन्तु ते विरथं चक्रुश्चत्वारश्चतुरो हयान् एकस्तु सारथिं जघ्ने चिच्छेदान्यः शरासनम् तं बद्ध्वा विरथीकृत्य कृच्छ्रेण कुरवो युधि कुमारं स्वस्य कन्याञ्च स्वपुरं जयिनो विशन् तच्छ्रुत्वा नारदोक्तेन राजन् सञ्जातमन्यवः कुरून् प्रत्युद्यमं चक्रुरुग्रसेन प्रचोदिताः सान्त्वयित्वा तु तान् रामः सन्नद्धान् वृष्णिपुङ्गवान् नैच्छत्कुरूणां वृष्णीनां कलिङ्कलिमलापः जगामहास्तिनपुरं रथेनादित्यवर्चसा ब्राह्मणैः कुलवृद्धैश्च वृतश्चन्द्रैवग्रहैः गत्वा गजाह्वयं रामो बाह्योपवनमास्थितः उद्धवं प्रेषयामास धृतराष्ट्रं बुभुत्सया सोऽभिवन्द्याम्बिकापुत्रं भीष्मं द्रोणं च बाल्हिकं दुर्योधनं च विधिवद्राममागतमब्रवीत् तेति प्रीतास्तमाकर्ण्यप्राप्तं रामं सुहृत्तमं तमर्चयित्वाभिययुः सर्वे मङ्गलपाणयः तं सङ्गम्य यथा न्यायङ्गामर्घ्यं च न्यवेदयन् तेषां ये तत्प्रभावज्ञाः प्रणेमुः शिरसा बलं बन्धून् कुशलिनः श्रुत्वा पृष्ट्वा शिवमनामयम् परस्परमथो रामो बभाषे विक्लवं वचः उग्रसेनः क्षितीशेषो यद्व आज्ञापयत्प्रभुः तदव्यग्रधियः श्रुत्वा कुरुद्धम् आविलम्बितम् यद्योऽयं बहवस्त्वेकं जित्वा धर्मेण धार्मिकम् अबध्नीताथ तन्मृश्ये बन्धूनामैक्यकाम्यया वीर्यशौर्यबलोन्नद्धमात्मशक्तिसमं वचः कुरवो बलदेवस्य निशम्योचुः प्रकोपिताः अहो महच्चित्रमिदं कालगत्या दुरत्यया आरुरुक्षत्युपानद्वैशिरो मुकुटसेवितम् एते यौनेन सम्बद्धाः सह शय्यासनाशनाः वृष्णयस्तुल्यतान्नीतास्मद्दत्तनृपासनाः चामरव्यजने शङ्खमातपत्रं च पाण्डुरम् किरीटमासनं शय्यां भुञ्जन्त्यस्मदुपेक्षया अलं यदूनान्नरदेवलाञ्छनैर्दातुः प्रतीपैः फणिनामिवामृतम् येऽस्मत्प्रसादोपचिता हि यादवा आज्ञापयन्त्यद्य गतत्र पावता कथमिन्द्रोऽपि कुरुभिर्भीष्मद्रोणार्जुनादिभिः
अदत्तमवरुन्धीतसिंहग्रस्तमिवोरणः। श्रीशुक उवाच जन्मबन्धुश्रियोन्नद्धमदास्ते भरतर्षभ आश्राव्य रामं दुर्वाच्यमसभ्याः पुरमाविशन् दृष्ट्वा कुरूणान् दौश्शील्यं श्रुत्वा वाच्यानि चाच्युतः अवोचत्कोपसंरब्धो दुष्प्रेक्ष्यः प्रहसन्मुहुः नूनन्नानामदोन्नद्धाः शान्तिन्नेच्छन्त्यसाधवः तेषां हि प्रशमोदण्डः पशूनां लगुडो यथा अहो यदोन् सुसंरब्धान् कृष्णं च कुपितं शनैः सान्त्वजित्वाहमेतेषां शममिच्छन्निहागतः त इमे मन्दमतयः कलहाभिरताः खलाः तं मामवज्ञाय मुहुर्दुर्भाषान्मानिनो ब्रुवन् नोग्रसेनः किल विभुर्भोजवृष्ण्यन्धकेश्वरः शक्रादयो लोकपाला यस्यादेशानुवर्तिनः सुधर्माक्रम्यते येन पारिजातो मराङ्घ्रिपः आनीय भुज्यते सोऽसौ न किलाध्यासनार्हणः यस्य पादयुगं साक्षात् श्रीरूपास्तेऽखिलेश्वरी स नार्हति किल श्रीशो नरदेवपरिच्छदान् यस्याङ्घ्रिपङ्कजरजोऽखिललोकपालैर्मौल्युत्तमैर्धृतमुपासिततीर्थतीर्थम् ब्रह्मा भवोऽहमपि यस्य कलाः कलाया श्रीश्चोद्वहेम चिरमस्य नृपासनं क्व भुञ्जते कुरुभिर्दत्तं भूखण्डं वृष्णयः किल उपानः किल वयं स्वयं तु कुरवः शिरः अहो ऐश्वर्यमत्तानां मत्तानामिव मानिनाम् असम्बद्धा गिरो रोक्षा कः सहेतानुशासिता अद्य निष्कौरवें पृथ्वें करिष्यामीत्यमर्षितः गृहीत्वा हलमुत्तस्थोदहन्निव जगत्त्रयं लाङ्गलाग्रेण नगरमुद्विदार्य गजाह्वयम् विचकर्षस गङ्गायां प्रहरिष्यन्नमर्षितः जलयानमिवाघूर्णं गङ्गायान्नगरं पतत् आकृष्यमाणमालोक्य कौरवा जातसम्भ्रमाः तमेव शरणं जग्मुः सकुटुम्बा जिजीविषवः स लक्ष्मणं पुरस्कृत्य साम्बं प्राञ्जलयः प्रभुं राम रामाखिलाधारप्रभावन्न विदामते मूढानान्नः कुबुद्धीनां क्षन्तुमर्हस्यतिक्रमम् स्थित्युत्पत्त्यप्यजानान् त्वमेको हेतुर्निराश्रयः लोकान् क्रीडनकानीश क्रीडतस्ते वदन्ति हि त्वमेव मूर्ध्नीदमनन्तलीलया भूमण्डलं बिभर्षि सहस्रमूर्धन् अन्ते च यस्वात्मनिरुद्धविश्वशेषे द्वितीयः परिशिष्यमाणः कोपस्तेऽखिलशिक्षार्थं न द्वेषान्न च मत्सरात् बिभ्रतो भगवन् सत्त्वं स्थितिपालनतत्परः नमस्ते सर्वभूतात्मन् सर्वशक्तिधराव्यय विश्वकर्मन्नमस्तेऽस्तु त्वां वयं शरणं गताः। श्रीशुक उवाच एवं प्रपन्नैः संविघ्नैर्वेपमानाजनैर्बलः प्रसादितः सुप्रसन्नो माभीष्टेत्यभयं ददौ दुर्योधनः पारिबर्हं कुञ्जरान् षष्टिहायनान् ददौ च 12 शतान्ययुतानि तुरङ्गमान् रथानां 6 रौक्माणां सूर्यवर्चसां दासीनां निष्ककण्ठीनां 100 दुहितृवत्सलः प्रतिगृह्यतु तत्सर्वं भगवान् सात्वतर्षभः ससुतः सस्नुषप्रागात् सुहृद्भिरभिनन्दितः ततः प्रविष्टः स्वपुरं हलायुधः समेत्य बन्धूननुरक्तचेतसः शशंस सर्वं यदुपुङ्गवानां मध्ये सभायां कुरुषस्व चेष्टितम् अद्यापि च पुरं ह्येतत्सूचयद्रामविक्रमम् समुन्नतं दक्षिणतो गङ्गायामनुदृश्यते
इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे हास्तिनपुरकर्षणरूपसङ्कर्षणविजयो नाम अष्टषष्टितमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।